किं? मम नाम श्रीनिधि। श्रीनिधि, भवत्याः ग्रामस्य नाम किं? मम ग्रामस्य नाम नन्देश्वर। भवती श्लोकं वक्तुं जानाति वा? आं महोदय। भवती भवत्यः अपि श्लोकं वदति वा? ॐ श्री सद्गुरु सिद्धलिङ्गेश्वर परब्रह्मणे नमः। ॐ श्री सद्गुरु दुण्डेश्वर परब्रह्मणे नमः। ॐ श्री कृष्ण परब्रह्मणे नमः। अथ श्रीमद्भगवद्गीता अथ द्वादशोऽध्यायः भक्तियोगः। अर्जुन उवाच एवं सततयुक्ता ये भक्ता स्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेशमनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमा मताः। एतक्षरमनिर्देशम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थलचलं ध्रुवम् संनियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ये प्राप्नुवन्ति मामेव सर्वभूतैते रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहावद्भिरोऽप्यते। एतु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषां समुद्धर्तः मृत्युसंसारसागरात् भवामि मच्चिरात् पार्थ मय्यावेशितचेतसाम् मय्येव मनः दत्स्व मयि बुद्धिं निवेशय निवशिष्यसि मय्येव ऊर्ध्वं न संशयः। अतच्चित्तं समादातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामि चाप्तुं धनञ्जय। अभ्यासप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। अतैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागः ततः कुरु यथात्मानं। श्रेयो हि ज्ञानमभ्यासात् ज्ञानं विशिष्यते ज्ञानात् कर्मफलत्यागः त्यागात् शान्तिरनन्तरम्। अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः। मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः। यस्मान्नोद्यते लोको लोकानोदितचेच्छयः हर्षामर्षभयोद्वेगैः मुक्तो यः स च मे प्रियः। शुचिर्दक्षः उदासीनो वदव्यतः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः। यो न रुष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्यः स मे प्रियः। समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समसङ्गविरजितः तुल्यनिन्दास्थितिर्मान्यः सन्तुष्ट येन कान्यचितः अनिकेतस्थिरमति भक्तिमान्यः स मे प्रियः। एतु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धानामत्परमाः भक्तस्येतु मे प्रियः। ओम शांति शांति शांति।
ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णसंवादे 12 अध्यायः